तं वरुणये सहस्रं यज्ञाः पाशा विततामहान्तः तेभिर्नो अद्य सवितोतविष्णुर्विश्वे मुञ्चन्तु मरुतः स्वर्गाः स्वाहा इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरुभ्यः स्वर्गेभ्यः इदं नमः ओम अयाचाग्नेश्वर विशक्तिपास्य सत्यविश्वमयासि अयानो यज्ञं महासियानो वेहि भेषजं स्वाहा इदमग्रे ऐसे निगन्नमः ओम उदुत्तमं वरुणपाशमध्वनवागमं विमध्यमं श्रुताय वयम आदित्यनते तवानागसो अदितये स्याम स्वाहा इदं वरुणायादित्यायादितये च इदं नमः ॐ भवतन्नः समरसौ सकेतसावरे भसौ मायज्ञं हिंसिष्टं मायजपतिं जातवेदसौ शिवो भवतमर्त्यनः स्वाहा इदं जातवेदो